नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहुवे सेनान्ये दिशाञ्चपतये नमो नमः। वृक्षेभ्यो हरिकेशेभ्यो वशोनामतये नमो नमः। सस्मिन्नराय दुषेमते पतेनामतये नमो नमः। बभ्रसाय विव्याधिरेणानामतये नमो नमः। हरिकेशाय विविधेवष्टानामतये नमो नमः। भवस्य हेतैतकतामतये नमो नमः। रुद्राय तथा विनेक्षेत्राणामतये नमो नमः। सूताय हन्त्याय वनानामतये नमो नमः। योगिताय तपतये वृक्षाणामतये नमो नमः। मन्त्रिणे वाणिजाय कक्षाणामतये नमो नमः। भुवन्तये पार्वस्फुटायोषधीनामतये नमो नमः। उच्चै क्रोशाय क्रन्दय देवतेनामतये नमो नमः। प्रत्तवेदाय धावते सत्त्वनामतये नमः। नमः सहमानाय व्याधिनेनापतये नमो नमः। ककुवाय निषङ्गिणे स्तेनानामपतये नमो नमः। निषङ्गिण यशुदिवते शुक्राणामतये नमो नमः। पञ्चते परिपञ्चते स्थायुनामतये नमो नमः। निषेवे परिचयायारण्यानामतये नमो नमः। शिवाविभ्यादिकागं सत्यं सदामतये नमो नमः। श्रीमद्योलकञ्चरव्यपकन्तानामतये नमो नमः। गिरिचराय कुलिञ्चानामतये नमो नमः। युष्मध्यातन्भाविभ्यश्च वो नमो नमः। आतन्वानेभ्यः प्रतिदनानेभ्यश्च वो नमो नमः। आयश्चध्याभ्यसभ्यश्च वो नमो नमः। स्वस्याभ्यश्च वो नमो नमः। आसीनेभ्यश्च वो नमो नमः। स्वभद्रोजाभ्यश्च वो नमो नमः। तिष्ठध्यादावद्यश्च वो नमो नमः। सभाभ्यः सभापतिभ्यश्च वो नमो नमः। अश्वेभ्यः अश्वपतिभ्यश्च वो नमः। नमः आभ्यादिनेभ्यो विभेद्यन्तेभ्यश्च वो नमो नमः। उगुणाभ्यः सर्वमहेभ्यश्च वो नमो नमः। श्रुतेभ्यः श्रुतपतिभ्यश्च वो नमो नमः। व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः। गृणेभ्यो गणपतिभ्यश्च वो नमो नमः। विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः। माहभ्यः क्षल्लकेभ्यश्च वो नमो नमः। रथेभ्यो रथेभ्यश्च वो नमो नमः। रथेभ्यो रथपतिभ्यश्च वो नमो नमः। सेनाभ्यः सेनानिभ्यश्च वो नमो नमः। क्षत्रभ्यः सङ्ग्रहेत्रभ्यश्च वो नमो नमः। स्थक्षभ्यो रथकारेभ्यश्च वो नमो नमः। कुलायेभ्यः कर्मारेभ्यश्च वो नमो नमः। पुण्यश्रेभ्यः निषादेभ्यश्च वो नमो नमः। शिशुकृभ्यः जन्मकृत्यश्च वो नमो नमः। मृगयोभ्यः स्वयभ्यश्च वो नमो नमः। श्वभ्यः शबरिभ्यश्च वो नमः। नमः भवाय च रुद्राय च नमः। शर्वाय च पशुपतये च नमः। नीलग्रीवाय च त्रिकण्ठाय च नमः। कवर्दिने च साक्षाय च शतधन्वने च नमः। गिरिशाय च विविट्टाय च नमः। मेढष्टमाय च यशुमते च नमः। ह्रस्वाय च वामनाय च नमः। बृहते च वर्षये च नमः। वृद्ध्वाय च समृद्ध्वने च नमः। अग्रिगाय च प्रथमाय च नमः। अश्वेचाय च नमः। शेग्रियाय च शेव्याय च नमः। पूर्व्याय च वस्वन्त्याय च नमः। स्रोतस्याय च देव्याय च नमः। ज्येष्ठाय च कृष्णाय च नमः। पूर्वजाय च परजाय च नमः। मध्यमाय च वल्लभाय च नमः। जगन्याय च प्रतिसर्याय च नमः। याम्याय च क्षेम्याय च नमः। उर्वर्याय च कल्याय च नमः। श्लोक्याय च अवधान्याय च नमः। मध्याय च कक्षाय च नमः। श्रवाय च नमः। आशुषेणाय च